श्रीमत् वाल्मीकिरामायणं सुन्दरकाण्डं सप्तचत्वारिंशः सर्गः हनुमता रावणपुत्रस्य योद्धेनापतितान् हनुमता सानुचरान् सवाहनान् निशम्य राजा समरोद्धन्मुखम् कुमारमक्षं प्रसमैक्षताक्षम् स तस्य दृष्ट्या अर... अर्पण अर्पणसंप्रचोदितः प्रतापवान् काञ्चन वि चित्रकार्मुकः समुत्पपातात् म्युदीरितो विजातिमुख्यैर्हविषेव पावकः ततो महान् बालदिवाकरप्रभम् प्रतप्त जांबूनद जाल रतम समस्थ समस्थाय ययौ सवीर्यवान महाहरिं तं प्रति प्रति नै रुदर्ज रुदर्शबह संचयाजितं प्रतप्त जांबूनद दजला लविचित्रं पताकिनं रत्नविभूषित तद्वजं मनोजवाष्टाश्वरैः सुयोजितं सुरा सुरा दृष्णमसङ्गचारिणं तड् तद, समाहितं सतूनप न सतू यथा क्रमावेशित शक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना स हेमना स हेमदात्रा स हेमताम्रा शशिसूर्यवर्चसा दिवाकराबं रतमास्थितस्ततः स निर्जगाम अतुल अतुल्यविक्रमः अमरतुल्यविक्रमः सपूरम सपूरयन् स्वं च महीं च साचलां तुरङ्गमातङ्ग महारतस्वनैः बलैः समेतैः सहतोरणास्ति सहतोरणस्थितं समर्थमासीनमुपागमत्कपिं सतं समासाद्य हरिं हरिक्षणो युगान्तकालाग्निमिव प्रजाक्षये अविस्थित विस्मित जात संभ्रम समीक्ष दाक्षो बहुमान चक्षुषा सतस्य वेगम च महात्मनः पराक्रमम चारिशु रावणात्मजः विचारयन् सवं च बलं महाबलो युगक्षयेवर्धत सजात प्रसमीक्ष्य विक्रमम् संयति दुर्निवारणं समाहितां ताम्या या हनुमन्तमाहवे प्रचोदयामास शितै ततः कपिं तं प्रसमीक्ष्य गर्वितं श्रम शत्रुपराजयोचितं जोचित अवैक्षताक्षदीर्णमा सब पानी प्रगृहित हेम निष्काचारुकुंडल साशु परा क्रम कपि तय बभूवा प्रतिम सुरा संभ्रमत

तस् वीर सुकुमार सु मुखा प्र पतत्रि सुवर्ण पंका सवि सविषा निवरगा सो विमोक्ष शरा नीन कपी मूर्ध्य मूर्ध्यतांग्यंग्यड़यत सतई शरूर्धनिमं निपात क्षर नृसृग्दी सृग्दी सृद्दिधव विविश वि तते तनेत्र नवोदितादीब शरांशुमा व्यराज दादीवांशु मलिक तत प्लवंगादि प्लवंगादिप मंत्री सत्तम समीक्ष तम राजवराज व्रणे उदग्र चिरायुध पूर्यत चाहवोन्मुख समंदराग्रस्य इवांशु माली वि इवांशु माली विवृद्ध बहुवीर्य संवृतः कुमारमक्षम सबलम सवा सवाहनम ददाह नेत्राग्नि मरीचि विस्तता तथ सबानासन शक्र शरप्रवशो युधि ब्रुदह. शरान्मोचाक्षुहरीशरा चले बलाहको वृष्टिवाचलोत में कपीतस्तम क्रम प्रवृद्ध तेजो बलवीर सायक कुमार प्रसमीक्ष संयुगे ननाद शादन तुल्य निस्वन सपाल भावादुदीर्यदर्ता प्रवृद्ध मनु प्रतिमं रणे गजो महाकूपमिवावृतं रुत्रने त्रनय सतेन बानय ही प्रसबम निपाति ताईश चकारन आदम धनन आदिस्वन हा घनन आदनस्वित निस्वन हा समुद्सहेन आशुन न गोर दर्शन हा तमुद्पतन तम समाबिद्रवादबली स राक्षसानं प्रवरः प्रतापवान् रतिरतिश्रेष्ठतरः किरञ्जरैः अ ततां चरांस्तस्य हरिन् विमोक्षयन् चचार वीरपतिवायुसेविते शरान्तरे मारुतवद् निष्पतन् मनोजव संयति भीमविक्रमः तता तवानासनमाहमेन् वोनुकम् स्वमास्तृणन्तं विविदैः अवेक्षताक्षं अवैक्षताक्षं बहुमानचक्षुषा जगाम चिन्तां स च मारुतात्मजः ततः शरैः भिन्नभुजान्तरः कपिः कुमारवर्येण महात्मना नदन् महाभुजः विचिन्तयामासरणे पराक्रमम् अब वाला दिवाकर प्रभ कौत्यय कर्म महान महाबल न चास्व कर्म शालिन मतिरत्र जायते अयम महात्मा च महाश वीर सहस्य सहयुगे असंशय कर्म गुणोद क्षै मुनि मुनिभिश्च पूजितः पराक्रमोत्साह विवृ विवृद्धमानसः समीक्षते मां प्रमुखो ग्रतस्थितः पराक्रमो ह्यस्य मनांसि कम्पते सुरासुराणामपि शीघ्रकारिणः न क्लवयम् ना उपेक्षितः भवेदेक्ष पराक्रमो ह्य रणे विवर्धते प्रमा हम रोचसे रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगं तु परस्य तर्कयन् स्वकर्मयोगं च विगा विदाय वीर्यवान् चकारवेगं तु महाबलस्तदा मतिं चक्रेस्य वदे असतस्यता नष्टवरान महाहयान समाहितान बारसहान विवर्तने जगान वीरफ पतिवायु सेविते तलप्रहारे पवनात्म जखपी ततस्तले ना भिहतो महारतह सतस्य पिंगादि पपा पमंत्रि निर्जितह सबग्ननीडफ परिवृत्त कुबरह पपात भूमोगत वाजिरम्बरात् सतं परित्यज्य सकानुक सखानुक खड्गदरस्वमुत्पतन् ततो वियोगादृशिरुग्र वीर्यवान् विहाय देहं मरुतामिवालयम् कपिस्ततस्तदम् अम्बरे पतत्रिराजा पतत्रिराजानिलसिद्धसेविते समेत्यं तं मारुतवेगविक्रमः क्रमेण जग्राह च पादयो दृढं सतं समाविद्य सहस्रशक्ति कपि महोरगं गृह्य इवांड जयश्वरः मोचवेगात् पितृ तुल्य विक्रमो महितले संयति वानरोत्तमः सबग्न बाहुर्कटिपयोदरः क्षरन श्रृंग श्रृन्नर्मतिरतास्तिलोत तिलोचनः सम्भिन्न सन्धि प्रविकीर्णबन्धनो हतक्षितौ वायुसुतेन राक्षसः महाकपिभूमितले निपीड्य तम्

कुमारमक्षं मेक्षणं तदेव वीरोभिजगामतोरणं कृतक्षणकाल इव प्रजाक्षये इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे सप्त सप्तचत्वारिंशः सर्गः